जय कृष्ण श्रीमद्भगवद्गीता श्री अध्यायक्रमाङ्कदोन् अध्यायाचनावय साङ्ख्ययो ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सञ्जय उवाच तन् तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच उतस्त्वाकष्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन क्लैवम् पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तो तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणै च मधुसूदन इषुभिप्रतियोत्स्यामि पूजार्हा वरिसूदन गुरु नहत्वा हिमानुभावर श्रेयो भोगं भयक्षमापी हलोके हत्वार्थ कामांसु गुरु निहेवा मुन्य रुदिर प्रदीक्षान नचायत द्विधमक कतरन्नोगरियो यद्वा जये माया दिवानो जये युहु यानेव हत्वान् जिगीर्विषामस्तेव स्थिताः प्रमुखे धार्दराष्ट्राः कार्पण्यदोषोपहतः स्वभाववृच्छामित्वान् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहितन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जय उवाच एवमुक्त्वा ऋषी गुडाकेश परन्तप न योऽस्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेश रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोष्यानन्वशोचस्त्वं प्रज्ञावातंश्च भाषसे गतासून गतासूंश्च नानुशोचन्ति पण्डिताः न त्वे माहे जातुनासन् न त्वन्येमे जनाधिपाः न चैव न सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारे यौवने जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षस्वभारत यं व्यथयं व्यथयन्त्येते पुरुषं पुरुषवर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टस्त्वनयोस्तत्त्वदर्शिभिः अविनाशितु तत्विद्धि येन सर्वमिदन्ततं विनाशमवयस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्त्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत य एनो वेत्य हन्तारणे यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्ये य एनमजमौ व्ययं कथं स पुरुषः पार्थ हन्तिकम् सांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा न्यन्यानि संयाति नवानि देहि नैनै छिन्दन्ति शस्त्राणि नैनन्दहति पावकः न चैनं क्ले न शोषयति मारुतः अच्छेद्योयमदाय्योऽयम् अक्लेद्योशोष्य एव च नित्यः सर्वगतस्थाणु अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वेन नानशोचितुमरहसि अथचैननित्यजातन् नित्यं वा मन्यसे मृतं तथापित्वं महाबाहो नैवमशोचितुमरहसि जातस्य हि ध्रुवो मृत्यु जन्म मृतस्य च तस्मादपरिहार्येर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतान्यो व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवश्चैनमन्यश्शृणोति श्रुत्वाप्येन वेदन चैव कश्चित् देहि नित्यमवध्योयन् देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य नविकम्पितुमर्हसि धर्म्याद्धि युद्धाच्छ्रेयोन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपातं सुखि क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यम् सङ्ग्रामं न करिष्यसि ततस्वधर्मं कीर्तिं च धीत्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते वयं सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषाय च त्वं बहुमतो भूत्वा यास्यसिलाघवम् अवाच्य वादांश्च बहून् वदिषन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यन् ततो दुःखतरन् किम् हतो वा प्राप्स्यसि स्वर्गं जीत्वा वा भोक्ष्यसे महीं तस्मादुत्तिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभा लाभौ जया जयौ ततो युद्धाय युज्यस्व नं पापम वापस्यसी विहिता सांख्ये बुद्धिर्योगैत्विमा शृणु बुद्ध्या युक्तो पार्थ कर्म बंधम प्रहास्यसि नेहा भिक्रमनाशोस्ति प्रत्यवायो न स्वल्पम् अप्यः सधर्मस्यत् महतो भयात्‌ वेवसायात्मिका बुद्धिल केके हकुरु नंदना बहुषाखा बुद्धयो वेवसायिनाम् यामि मां पुष्पितां वाचां प्रवधन द्विपश्चिता वेदमादरताः पार्थ नान्यन्दस्तीतिमादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया परुतचेतसाम् व्यवसायात्मिका समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानताः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा ते सङ्गोस्त्व कर्मणि योगस्थ कर्माणि सङ्गं धनञ्जय सिद्ध सिद्धो समो भूत्वा समत्वै योग उच्यते दूरेण ह्यवरं कर्म बुद्धि योगाध्यनंजय बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामय यदा बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधिक्यं प्रभाषेत किमासीतौ व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनास् सुखेषु विगतः स्पृहः वितरागभयक्रोधस्थितधीरुनिरुच्यते यः सर्वत्रानभिस्नेहस्ततत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसितमत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसस् सङ्गस्तेषुपजायते ध्यायतो विषयान् पुंसस् सङ्गस्तेषूपजायते सङ्गाः सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधाद्भवति सम्मोहस् स्मृतिविभ्रमः स्प्रति बुद्धिनाशो बुद्धिना शो बुद्धिना शाद् प्रणश्यते रागद्वेषभियुक्ताइस्तु विषयानिंद्रियाइश्चरण आत्मवशेषिर्विधेयात्माप प्रसादमधिगच्छदि प्रसादे सर्वदुखानाम् हानिरस्योपजायते

तदस्य हरति प्रज्ञा वायुर्ना वमिवाम्भसि तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्याय जागर्ति संयमी जाग्रति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रतिष्ठं समुद्रमाफ प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारस्सशान्तिमधिगच्छति एषा पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषद सुब ब्रह्म विद्यायै योग शास्त्रेश श्री कृष्ण संवादे सांख्य योगो नाम द्वितीयो अध्यायः ओम श्री कृष्णार्पणमस्तु जय श्री कृष्ण